नमः सोमाय च रुद्राय च नमः सोमाय च रुद्राय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमस्ताम्राय चारुणाय च नमस्ताम्राय चारुणाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः शङ्गाय च पशुपतये च नमः शङ्गाय च पशुपतये च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः उग्राय च भीमाय च नमः उग्राय च भीमाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अग्रे वदाय च दूरे वदाय च नमो अग्रे वदाय च दूरे वदाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च
नमो हन्त्रे च हनीयसे च नमो हन्त्रे च हनीयसे च नमो हन्त्रे अनदर्थं नमो हन्त्रे च हनीयसे च नमो हन्त्रे च हनीयसे च नमो हन्त्रे च हनीयसे च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमस्ताराय च शम्भवे च मयो भवे च नमस्ताराय नमः शम्भवे च मयो भवे च नमस्ताराय नमः शम्भवे च मयो भवे च नमस्ताराय च नमः शम्भवे च मयो भवे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे
वताय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो नमो वृक्षेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च this part. नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च वृक्षेभ्यो I want to hear the bhyo more pronounced. Harikeshebhyo, a bit more pronunciation on the bhyo when you go down. Okay, yeah, one more time. Quite good. Yeah. नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः शिवाय च शिवतराय च नमः शिवाय च शिवतराय च शिवतराय च शिवतराय च नमः शिवाय च शिवतराय च नमः शिवाय च शिवतराय च नमः
शिवाय च शिवधराय च नमस्तीर्त्याय च कोल्याय च नमस्तीत्याय च कूल्याय च नमस्तीत्याय च कूल्याय च नमस्तीर्त्याय च कोल्याय च नमस्तीत्याय च कूल्याय च नमस्तीत्याय च कूल्याय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च कोल्याय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कोल्याय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शाम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः सोमाय माय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः
शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः पार्याय च पार्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः प्रतरणाय चोत्तरणाय च नमः प्रतरणाय चोत्तरणाय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः शिवाय च नमः शिवाय नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः प्रतरणाय चोत्तरणाय च नमः प्रतरणाय चोत्तरणाय च नमः प्रतरणाय चोत्तरणाय च नमः शिवाय नमः शिवाय शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः
शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीत्याय च कूल्याय च नमः आर्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः नमः सोम्याय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च चोत्तरणाय च नम आचार्याय च लाड्याय च नम आचार्याय च लाड्याय च नम आचार्याय च लाड्याय च नमः षष्ट्याय च फेन्याय च नमः षष्ट्याय च पेन्याय च नमः षष्ट्याय षष्ट्याय च पेन्याय च नम आचार्याय च लाड्याय च नमः षष्ट्याय च फेन्याय च नम आचार्याय च लाड्याय च नमः षष्ट्याय च पेन्याय च नम आचार्याय च लाड्याय च नमः षष्ट्याय च पेन्याय च नम आचार्याय च लाड्याय च नमः षष्ट्याय च फेन्याय च नम आचार्याय च लाड्याय च नमः षष्ट्याय च पेन्याय च नम आचार्याय च लाड्याय च नमः षष्ट्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः सिकत्याय च प्रवाह्याय च नमः सिकत्याय च प्रवाह्याय च नम आचार्याय च लाड्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम आचार्याय च लाड्याय च नमः षष्ट्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय च नम आचार्याय च
लाद्याय च नमः नमः षष्प्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ठ्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ठ्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः शिवाय च नमः शिवाय च शिवतराय नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ठ्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः षष्ठ्याय नमः षष्ठ्याय. Okay, I'll say the whole thing and then we can do it. नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ठ्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः सोमाय च रुद्राय च नमस्ताम्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो
भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ट्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वताय च दूरे वताय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ट्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय So it's not for नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ट्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय च